इदानीं गङ्गन्नाथ झा परिसरस्य प्राध्यापकः अस्ति मनीष योगरान्वर्यः तेषाम् इदानीं कक्षा भविष्यति। अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। यदा नतो न यात्ययं शिवे हितां स्मरामिताम् अद्यतनेऽस्मिन् सत्रे समुपस्थिताः समेऽपि विद्वांसः सत्रेऽस्मिन् समुपस्थिताः सर्वेऽपि प्रतिभागिनः अद्य नूतनः विषयः नास्ति। भवन्तः तस्मिन् विषये बहुधा चिन्तनं कृतवन्तः। इदानीमेव अनूपमहोदयेन विषयः उपस्थापितः। आम्रम् आम्रुवा, यदि वृक्षवाचकः शब्दः यदा इष्यते तदा आम्रः इति प्रयोगः कर्तव्यः। यदा फलवाचकः शब्दः इष्यते तदा आम्रम् इति प्रयोगः कर्तव्यः। एतदेव अनूपमहोदयस्य वाक्यमेव मम विषयस्य आधारः। बहुधा अतः शब्दानां लिङ्गविचारः इति विषयम् अधिकृत्य किञ्चित् यथामति प्रस्तौमि। कदाचित् भवत्सु तादृशापि विज्ञाः अपि सन्ति ये तादृशानि पदानि जानन्ति। तत्तद् लिङ्गे यस्मिन् लिङ्गे तत्पदं निर्धारितम् अस्ति तस्मिन्नेव लिङ्गे तस्य प्रयोगमपि कुर्वन्ति। तादृशापि भवन्तः बहवः सन्ति। ये न जानन्ति ते एतद्द्वारा ज्ञातुम् अर्हन्ति। ये जानन्ति तेषां च इतोपि अभ्यासः पुनरभ्यासश्च भविष्यति इति विश्वसिमि। अत्र पीपीटीं दर्शयामि। पीपीटी दृश्यते खलु? शब्दानां लिङ्गबोधः इति चर्चया परिचर्चया सत्रमिदम् अग्रे सारयामः। भवतामपि प्रतिस्पन्दः अत्यन्तम् आवश्यकः। अतः भवन्तः सर्वेपि साहाय्यं कुर्वन्तु इति निवेदयामि। इदानीं सः विधिः उपयोगिनी इति वाक्यं शुद्धम् अशुद्धं वा? किमर्थम् अशुद्धम्? उच्यतां, चिन्ता नास्ति। ज्ञानसिन्धुः अस्ति खलु? किमर्थं विधिशब्दः पुंसि प्रयुज्यते, पुल्लिङ्गः। अतः किं स्यात् वाक्यं? सः विधिः उपयोगी इति साधु खलु? एवमेव सर्वत्र सन्धिः न कार्या इति इदानीं सरलमानकसंस्कृतं पठन्ति खलु? वदन्ति खलु सन्धिः सर्वत्र न कर्तव्यः। आलङ्कारिकाः वदन्ति चेत् विसन्धिदोषः जायेत, किन्तु भाषणे एतद् वाक्यं श्रूयते। तर्हि वाक्यं शुद्धं वा? किमर्थं? सन्धिशब्दोऽपि पुंसि पुल्लिङ्गः अयं शब्दः पुल्लिङ्गे अस्ति। अतः किं प्रयोक्तव्यं? सर्वत्र सन्धिः न कार्यः इति यदि प्रयोगः क्रियते, अथवा सर्वत्र सन्धिः कार्यः, सन्धिः आवश्यकः,
एवमेव अंजलिः दत्ता पूजां कुर्वन्ति खलु नाना सुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तः अंजलिः इति अंजलि शब्दः पुल्लिङ्गे अंजलि दत्तः पुष्पाञ्जलिः दत्तः इदानीं बालिकायाः कस्याश्चित् नाम भवति चेत् तत्र तु सा अंजलिः इत्येव प्रयोगः कर्तव्यः तादृशप्रसङ्गेषु चिन्तनीयम् तत्तु लोकप्रयोगवशात् इदानीम् अंजलि शब्दः हिंदी भाषासु स्त्रियामेव प्रयुज्यते एवं सुकस्य चञ्चुः रक्ता इति पदम् इति वाक्यम् एका एव वदति अन्येपि वक्तुम् अवसरान् लभेरन् अहं नाम न जानामि अतः मम दोषः एषः अस्ति खलु भोपालात् शिक्षाचार्य छात्रः शिक्षाशास्त्री किं नाम भोपालात् अस्ति खलु पृष्ठे नाम न स्मरामि सुकस्य चञ्चुः रक्तः रक्तः इति भवेत् खलु असाधु प्रयोगः तर्हि साधु किं श्यामदेवोऽपि अस्ति वा चञ्चु शब्दः स्त्रियां चञ्चु शब्दः स्त्रियां भवति खलु प्रमाणमपि अस्ति अतः सुकस्य चञ्चुः रक्ता भवति अतः चञ्चु शब्दः स्त्रियाम् एवं शब्दाः किमर्थम् अत्र उपस्थाप्यन्ते दैनन्दिनव्यवहारे वयम् ईदृशान् शब्दान् भृशं प्रयुञ्ज्महे एतादृशानां शब्दानां वयं दैनन्दिनवार्तालापे प्रयोगं कुर्मः कदाचित् अनवधानवशात् अज्ञानवशात् तत्र भ्रमः अस्माकं भवति अतः कतिचित् शब्दाः भिन्नलिङ्गशब्दाः लोके भिन्नलिङ्गे प्रयुज्यन्ते एवमपि भवति अतः एते शब्दाः अत्र उपस्थापिताः अतः सुकस्य चञ्चुः रक्तः इति अशुद्धम् अतः रेड् कृतमस्ति अतः रक्तम् इति कृतमस्ति चञ्चुः तत्र पुल्लिङ्गे अपि भवति अथवा कोशेषु स्त्रियामेव प्रयुक्तः चञ्चु शब्दः पुंसेऽपि अस्ति पुंसि क्वचित् प्रमाणम् अस्ति चेत् देयम् बाहुलकात् क्वचित् प्राप्यते चेत् मत्कृते प्रेषयतु वाट्सप् करोतु चञ्च बाहुलकात् एवं भवति चञ्चुः इदानीं लिङ्गानुशासनम् इति दुर्गासिंह महोदय विरचितं लिङ्गानुशासनम् इति लिङ्गानुशासनम् इति विषयम् अधिकृत्य एकः ग्रन्थः तत्रापि चञ्चु शब्दः स्त्रियामेव प्रोक्तः अस्ति अस्तु इदानीं गुरुणा आशीः प्रदत्ता शुद्धं वा अशुद्धम् माइक कस्य हस्ते अस्ति कस्य हस्ते अस्ति माइक न दृश्यते ज्ञानसिन्धुः वदतु प्रदत्तम् इति अस्ति भवति किं भवेत् किं भवेत्
आशीः प्रदत्तम् इति चिन्तयामि स्त्रियाम् अपि न स्यात्। चिन्तयामि इति न चलति खलु चिन्तयामि इति वदति चेत् तत्र सन्देहः उदेति न चिन्तयामि इत्युक्ते निश्चयः नास्ति खलु साधु प्रयोगः आशिष् शब्दः स्त्रियाम् अस्ति किमर्थम् इति अयं शब्दः अस्माभिः भृशं प्रयुज्यते खलु आशीर्वादः इति वदामः तदा पुल्लिङ्गः आशीर्वादः प्रदत्तः आशीः प्रदत्तः प्रदत्ता आशीर्वचनं प्रदत्तम् एवं भवितुमर्हति एवं अत्र यः विद्वान् अस्ति स एव जानाति अन्यः न जानाति इति नास्ति येन एकवारं परिचयः प्राप्तः सः जानाति इदानीं भवतां पुरतः इदानीम् आशीः इति शब्दः आगतः इदानीं भवद्भिः श्रुतः अग्रे यदा कदापि आशीः इति भवति चेत् भवतां संज्ञाने आगच्छति ओ एतद् स्त्रियां भवति आशीः प्रदत्ता केन प्रदत्ता गुरुणा प्रदत्ता अन्येन केन प्रदत्ता भगवता प्रदत्ता भारतस्य संसद् उत्तमः इति वाक्यं उत्तमा किमर्थम् संसद शब्दः स्त्रियां भवति अतः उत्तमः इति विशेषणमेव खलु तो भारतस्य एतद् अशुद्धम् अस्ति अतः शुद्धं किं स्यात् भारतस्य संसद् उत्तमा इति एषा परिषद् अस्ति सर्वे वदन्ति सम्यक् अथवा केचित् वदन्ति केचित् वदन्ति एषा अग्रे कः अस्ति त्रिपुण्डधारी उपनेत्रधारी च किं नाम किं नाम प्राञ्जलः प्राञ्जलः यद् वदति तद्देव मम मतं केचित् तादृशा अपि सन्ति प्राञ्जलः शुद्धं वदति चेत् मम मतं शुद्धं सा शुद्धं वदति चेत् मम मतम् अशुद्धम् एवमपि केषाञ्चन अस्ति सम्यक् अस्ति भवतां मतं सम्यक् अस्ति अन्ये भवन्तं किं कुर्वन्ति अनुवर्तन्ते परिषद् शब्दोऽपि स्त्रियाम् अस्ति अतः परिषदि के जनाः सन्ति अस्यां परिषदि के जनाः सन्ति अस्माकं विश्वविद्यालयेन काचित् परिषद् घटिता चलो क्या भारते विद्यमानानां संस्कृत विश्वविद्यालयानां कुलपतीनां काचित् परिषद् अस्ति तस्याः परिषदः नाम जानन्ति वा सरलमानक संस्कृतम् इति प्रतिवेदनं पठितवन्तः खलु सरलमानक संस्कृतं तस्य प्रतिवेदनस्य निर्माणं राष्ट्रीय संस्कृत परिषदा कृतं कया कृतं राष्ट्रीय संस्कृत परिषदा कृतं एवं केवलं ज्ञानमेव न ह्यः अपि मया एतद् विषये उक्तं शब्दस्य ज्ञानमात्रेण सिद्धिर्न भवति अपि तु ज्ञानं पुनः ज्ञातस्य अंशस्य वारं वारम् अभ्यासः तेन सह ज्ञातांशः दृढः भवति पुनः अभ्यासः पुनः तस्य प्रयोगश्च एवं तस्य ज्ञानं तद्विषये विश्वासः अहम् एवं चिन्तयामि चेत् विश्वासः नास्ति एतत् पुल्लिङ्गे अस्ति इति अहं चिन्तयामि इत्युक्ते तत्र प्रयोगे विश्वासः नास्ति ज्ञानं स्यात् तत्र विश्वासः स्यात्
तस्य वारं वारम् अभ्यासः स्यात् पुनः तस्य व्यवहारे प्रयोगः स्यात् तदा सः विषयः अधिगतः भवति तस्मिन् विषये अस्माकम् अधिकारः भवति अतः एषा परिषद् अस्ति इति शुद्धम् विद्युद्गतः हिंदी भाषायाम् अपि बिजली गई तो संस्कृतज्ञा अपि हिंदी ता स्वीकृतवन्तः विद्युत् गता इति अतः विद्युत् गतः इति असाधु प्रयोगः विद्युत् गता विद्युत् शब्दः स्त्रियां प्रयुज्यते अतः विद्युत् शब्दस्य वयं प्रतिदिनं प्रयोगं कुर्मः एवं स्रक् उत्तम सम्यक् साधु असाधु स्रक् इत्युक्ते किम् माला तो स्रक् उत्तम साधु प्रयोगः उपानत् उत्तमः उपानत् इत्युक्ते पाद एतदपि स्त्रियाम् एव प्रयुज्यते रूपाणि कथं चलन्ति रूपाणि उपानत् उपानहौ उपानः उत्तमं सम्यक् अग्रे सरामः भगवतः महिमा अनुपमः साधु अस्ति किमर्थं महिमान् महिमन् शब्दः महिमा इति महिमन् नकारान्तः शब्दः कथं रूपाणि भवन्ति उत्तमम् अतः एतत् रूपाणि अपि ज्ञातव्यानि तो महिमा अनुपमः इति शुद्धः प्रयोगः सामान्यतः हिंदी भाषायां महिमा इति कन्यायाः नाम भवति पुनः तस्मिन्नेव अर्थे भी प्रयुज्यते आपकी महिमा अपरंपार है ना उसकी महिमा न्यारी वदन्ति खलु अतः प्रादेशिक भाषायां तु स्त्रियां प्रयोगः भवति किमर्थम् आकारान्तः इति चिन्त्यते किन्तु संस्कृते तु पुंसि प्रयोगः पुल्लिङ्गे एव महिमन् शब्दः एतस्य प्रयोगः भवति अतः भवतः महिमा अनुपमः नास्ति उपमा यस्य सः विश्वविद्यालयस्य गरिमा रक्षणीयः साधु प्रयोगः बाढम् इति वदन्ति मम लेखने दोषः नास्ति इति भवन्तः प्रमाणयन्ति सत्यं भवन्तः एवं किं प्रतिपुष्टिं यच्छन्ति चेत् अहम् इतोपि वाक्यानि रचयेयम् यथा महिमन् शब्दः तथैव गरिमन् शब्दः अतः एतद् शुद्धम् अस्ति एतत् कट् अभूत् शुद्धम् अस्ति किन्तु तत् लोपः अभूत् टेक्निकल एरर् टाइप 1 त्रुटि टाइप 1 त्रुटि जानन्ति न जानन्ति शोधछात्राः जानीरन् मया काचित् ध्वनिः श्रुता भाई हिंदी में बोलते हैं ना मैंने आवाज सुनी ध्वनि सुनी हिंदी भाषायां प्रयोगः भिन्नः तो यथा हिन्द्याम् उच्यते तद्वदेव संस्कृतं नास्ति अतः मया कश्चन किं स्यात् वाक्यपरिष्कारः मया कश्चन कश्चिद् वा ध्वनिः श्रुतः कस्य ध्वनिः श्रुतः
शुकस्य कोकिले सिंहस्य, कुक्कुरस्य, बिडालस्य, मूषकस्य, मशकस्य, एतत्तु अशुद्धमेव। तस्य व्याधिः महती अस्ति। महान तस्य व्याधिः महान् अस्ति। कस्मिन् लिङ्गे भवति एतदपि? व्याधि। इदानीं व्याधि शब्दः प्रायेण हिंदी भाषायां संस्कृतज्ञापि बहुत्र अहं श्रुतवान्, अतः वच्मि। तस्य अधिका व्याधिः अस्ति, महती व्याधिः अस्ति, एवं प्रयोगं कुर्वन्ति। अतः ईदृश प्रयोगेभ्यः अस्माभिः किं करणीयम्? सावधानैः जागरूकैः भवितव्यम्। सावधानम् ईदृश प्रयोगाः कर्तव्याः। वृत्तस्य परिधिः कः? सात्येव अत्र टेक्निकल एरर नास्ति। परिधिः इति परिधि शब्दोऽपि पुंसि एव। एवं एतान् शब्दान् वयं प्रायेण स्वीय दैनन्दिन वार्तालापे प्रयुञ्ज्महे, एतेषां प्रयोगं कुर्मः। अत्र अज्ञानवशात् कदाचित् भ्रमः अस्माकम् उदेति। कदाचित् एवं हिंदी भाषायां लोकभाषा प्रभावतः अथवा हिंदी भाषा प्रभावतः मातृभाषा प्रभावतः तत्र यः शब्दः यस्मिन् लिङ्गे प्रयुज्यते सः शब्दः तत्समः इति अस्माभिः स्वीकृत्य संस्कृतेपि तथैव तस्य शब्दस्य प्रयोगः विधीयते। किन्तु तत्र अस्माभिः किञ्चित् जागरूकैः भवितव्यम्। हिंदी भाषायां परिधि स्त्रियां भवितुम् अर्हति, महिमा इति स्त्रियां भवितुम् अर्हति। किन्तु संस्कृते यदा वयम् अनुवादं कुर्मः, लेखनं कुर्मः, भाषणं कुर्मः, प्रयोगं कुर्मः, तदा तु इमे सर्वेपि शब्दाः पुंसि एव प्रयोक्तव्याः, पुल्लिङ्गे एव प्रयोगः करणीयः। एवं पश्यन्तु, कदाचित् संस्कृते एवमपि दृश्यते, कश्चित् शब्दः भवति, सः कदाचित् पुल्लिङ्गे भवति, तस्य समानार्थकः शब्दः अन्यस्मिन् लिङ्गे भवति। यथा इदानीं वयं माला विषये उक्तवन्तः खलु, स्रग् इति अस्ति। स्रग् इत्युक्ते माला, माला स्त्रियाम् इति प्रसिद्धः शब्दः, अतः स्रग् अपि स्त्रियां भवेत् इति अस्माकं भवति। उपमानं वयं कुर्मः, सादृश्यं। तर्हि पुल्लिङ्गे शब्दवाचकः अपरः तत्समानार्थकः पदं, यद्यपि व्याकरणे भेदः अस्ति खलु, सुप्तिगन्तं पदं प्रातिपदिकार्थ एवं भेदः अस्ति, किन्तु सामान्यतः उभय शब्दयोः प्रयोगः उभयार्थे अस्ति। शब्दार्थे पद शब्दस्यापि शब्दार्थे प्रयोगः, शब्द शब्दस्यापि पदार्थे प्रयोगः दृश्यते। किन्तु शब्दः इति पुल्लिङ्गे, पदम् इति क्लीबे प्रयुज्यते। क्लीबे इत्युक्ते नपुंसकलिङ्गे। भवतां शब्दसम्पदा अपि अभिवर्धनं भवेत् इत्यपि मम उद्देश्यम्। एवमेव कर्णः इति पुल्लिङ्गे अस्ति, श्रोत्रम् इति नपुंसकलिङ्गे अस्ति। समानः अर्थः द्वयोरपि पदयोः, द्वयोरपि शब्दयोः समानः अर्थः, किन्तु कर्णः यदा प्रयुज्यते तदा पुल्लिङ्गप्रयोगः, श्रोत्रं यदा प्रयुज्यते तदा नपुंसकलिङ्गप्रयोगः भवति। एवं हि कायः इति पुल्लिङ्गे प्रयोगः, शरीरम् इति नपुंसकलिङ्गे प्रयोगः, द्वयोरपि समानः अर्थः।
एवमेव अवयव अवयवानां भेदः अवयविनः च भेदः अस्ति, लिङ्गभेदः अस्ति। इदानीं शरीरम् इति चिन्तयामश्चेत् नपुंसकलिङ्गे, नासिका जिह्वा अङ्गुलिः इति स्त्रियां भवन्ति। तो एवं लिङ्गनिर्धारणं वयं केवलं समानार्थकरूपेण अङ्गाङ्गी भावसम्बन्धरूपेण कर्तुं न शक्नुमः। तर्हि कथं कुर्मः? तर्हि शब्दानां लिङ्गबोधः, अयं शब्दः अस्मिन् अर्थे प्रयुज्यते, निर्धारणम्। एषः शब्दः पुल्लिङ्गे प्रयुज्यते, एषः शब्दः स्त्रियां भवति, एषः शब्दः नपुंसकलिङ्गे भवति इति कथं निर्णयं कुर्मः? तर्हि तस्य आधारत्वेन काव्यानि विद्यन्ते। काव्येषु शिष्टप्रयोगाः इति वयं वदामः खलु। तो काव्येषु यानि पदानि यस्मिन् लिङ्गे प्रयुक्तानि तेषां तथा ज्ञानं वयं प्राप्नुमः। क्वचित् अपवादाः अपि सन्ति। अतः एवमेव कोशपरिशीलनं, विविधाः कोशाः सन्ति। वाचस्पत्यं, शब्दकल्पद्रुमः, अमरकोशः, मेदिनीकोशः, आप्टेकोशः अपि अस्ति। विविधकोशग्रन्थाः अस्माकं संस्कृतपरम्परायां सन्ति। तत्तद् कोशेषु शब्दानाम् अर्थोऽपि दत्तः अस्ति। एकस्य शब्दस्य कति अर्थाः भवितुम् अर्हन्ति इति अनेकार्थकानाम् अपि तत्र बोधनं कृतम् अस्ति। पुनः कस्मिन् लिङ्गे सः शब्दः भवति, क्वचित् प्रत्ययानां क्वचित् व्युत्पत्तिरपि प्रदर्शिता भवति। अतः कोशाणां परिशीलनेन अपि एतन्निर्धारणं भवति। पुनः शिष्टभाषणश्रवणम्। इदानीं विदुषां यदा वयं भाषणानि शृणुमः तदा तैः यानि पदानि यथा प्रयुक्तानि तथा वयमपि प्रयोक्तुं शक्नुमः इति। व्याकरणम्। एवं सामान्यतः एतानि चत्वारि स्रोतांसि भवन्ति। तत्र प्रमुखरूपेण व्याकरणम् अस्ति एव, अन्येषामपि तथैव महत्त्वम् अस्ति। अतः अस्माभिः यदि सम्यक् शब्दप्रयोगः कर्तव्यः, सामान्यतः दोषाः कुत्र भवन्ति? द्वितीयाप्रयोगे दोषः न भवति। अहं पुस्तकं पठामि, तत्र सर्वत्र अमेव आगच्छति। अहं शुकस्य चञ्चुं पश्यामि, द्वितीयायाम् अमेव आगच्छति। पुल्लिङ्गे नपुंसकलिङ्गयोः सामान्यतः विभक्तिप्रयोगे तथा शङ्का न भवति। किन्तु यदि कर्मणि प्रयोगः अस्ति तत्रापि तान्तप्रयोगः अस्ति। मया पाठः पठितः अथवा पाठं किं प्रयोक्तव्यम्? इदानीं कर्तरि प्रयोगे यदि करोति अहं पाठं पठामि, तत्र किमपि कस्मिन्नपि लिङ्गे भवति चेत् चिन्ता न भवति, अहं पाठं पठामि। किन्तु कर्मणि यदि प्रयोक्तव्यं वाक्यं तर्हि मया पाठः पठ्यते, मया पाठं पठ्यते इति भवति चेत् असाधु प्रयोगः भवति। अतः तादृशप्रसङ्गेषु एतेषां लिङ्गज्ञानं शब्दानाम् अत्यन्तम् आवश्यकं भवति। तद्विना तत्र गतिर्भवितुम् एव नार्हति। एवमेव तव तु प्रत्ययविषयेऽपि बालकः गतवान्, बालिका गतवती, यानं गतं, यावत्पर्यन्तं कर्तृपदं कस्मिन् लिङ्गे अस्ति तद्ज्ञानं विना तव तु प्रयोगः न सम्भवति। एवमेव विशेषणप्रयोगेऽपि यावत्पर्यन्तं विशेष्यस्य ज्ञानं न भवति कस्मिन् लिङ्गे अस्ति तावत्पर्यन्तं विशेषणमपि तथा प्रयोक्तुं न शक्यते। एवं सामान्य तद्विषये एतद् ज्ञानम् अत्यन्तम् आवश्यकं भवति। अतः अस्माभिः एतत् ज्ञातुम् एतेषां चतुर्णां किञ्चित् अध्ययनं कर्तुं शक्यते, करणीयम्, अस्माभिः करणीयम्। यदा काव्याध्ययनं, एतत् प्रसिद्धं पद्यम् अस्ति, ज्ञानसिन्धुः
जानीते वा हा किमस्ति पठन्तु एकवारम् उत्तमं पद्यमस्ति भूलङ्केश्वर दीयतां याचते तेन मतिविक्रमस् आत्यापतिकिञ्चिद्गतम् प्रसङ्गः ज्ञायते खलु रामः कं प्रति वदति दशाननं प्रति वदति रावणं प्रति वदति किं पत्री नैष सहिष्यते मम मम एषः पत्री न सहिष्यते कीदृशः पत्री धनुर्जाबन्धबन्धुकृतः पत्री नैष सहिष्यते इदानीम् एषः इति अस्ति खलु संयोगः विप्रयोगश्च साहचर्यं विरोधिता एष इति पदेन पत्री इति शब्दः कस्मिन् लिङ्गे एवं काव्यादीनाम् अध्ययनेन पत्री इति सामान्यतः किं ज्ञायते पत्रं पत्री पत्रः तत्रापि भवति त्रिषु लिङ्गेषु तदपि भवति किन्तु अत्र पत्री शब्दः सरवाचकः बाणवाचकः यदा भवति तदा पत्री शब्दः स्त्रियां भवति पुल्लिङ्गे भवति एवमेव जनकजा दीयताम् एवं काव्यादीनाम् अध्ययनेन एवं ज्ञानम् अस्माकं भवति एवं एतत् काव्याध्ययनेन एतत् सामान्यम् एकम् उदाहृतं भवन्तः सर्वेपि संस्कृतज्ञाः छात्राः स्वस्वकक्षायां भवन्तः विभिन्नानि काव्यानि अधीतवन्तः पठितवन्तः अनुवादकाले भवद्भिः यः शब्दः प्रयुज्यते तस्य सकृत् स्मरणं करणीयं काव्ये मया एतत् शब्दः कुत्र पठितः तत्र कः प्रयोगः तदा अहम् एवं चिन्तयामि इति नागच्छति तत्र कालिदासेन एवं प्रयुक्तं यः चिन्तयामि इति उक्तवान् सः तथा मा भवतु अहं परिहासाय वदामि एवमेव कोशपरिशीलनम् अत्रैव एकं पदम् आगतं खलु कण्ठासृजा पङ्किलः कण्ठासृजा कण्ठात् अथवा कण्ठस्य कण्ठस्य एवं भवितुम् अर्हति कण्ठात् अस्रिज् अस्रिज् इति कस्मिन् लिङ्गे अस्रिज् इत्युक्ते रक्तं रक्तं तर्हि कस्मिन् लिङ्गे अस्ति इति कथं जानीमः तर्हि कोशः तत्र प्रमाणं भवति कोशाणां यदि अध्ययनं कुर्मः तर्हि तेन ज्ञायते अत्र उक्तमस्ति खलु अत्र शुष्कमांसविषये अधस्तनं पठन् रुधिरे सृक् लोहितास्र रक्तक्षतज शोणितम् रुधिरम् इति नपुंसकलिङ्गे अस्रिज् इति नपुंसकलिङ्गे लोहितम् इति नपुंसकलिङ्गे अस्रम् इति नपुंसकलिङ्गे रक्तम् इति नपुंसकलिङ्गे क्षतजम् इति नपुंसकलिङ्गे क्षतात् जायते खलु शोणितम् इति नपुंसकलिङ्गं लिङ्गे प्रयोगः भवति तो एवं कोशाणां यदा अमरकोशे अस्ति एवं कोशाणां यदा वयम् अध्ययनं कुर्मः परिशीलनं कुर्मः यस्मिन् शब्देपि अस्माकं सन्देहः उदेति इदानीं बहुत्र तन्त्रांशेषु एते कोशग्रन्थाः उपलभ्यन्ते इदानीं सर्वेपि दूरवाण्यां विभिन्नप्रकारकान् तन्त्रांशान् सञ्चालयन्ति तेषु तन्त्रांशेषु द्वित्राः एवं कोशसम्बन्धिनः तन्त्रांशाः भवितुम् अर्हन्ति तो तर्हि तद्वीक्ष्य वयं झटिति निर्णयं कर्तुं शक्नुमः अयं शब्दः अस्मिन् लिङ्गे प्रयुज्यते अतः तस्य कण्ठात् अस्रित् निर्गतम् निर्गता निर्गतो वा
हाँ, निर्गतम पतितम। हाँ, 10 मिनट। एवं व्याकरणम् अस्ति। व्याकरणे भवन्तः सर्वेपि जानन्ति वा? लिङ्गानुशासनमपि अस्ति, विभिन्नानि प्रकरणानि अपि सन्ति, प्रत्ययाः सन्ति। येषाम् आधारेण एतत् ज्ञानं भवति। एतत् ज्ञान्ताः ये केऽपि भवन्ति, रामः, रागः, त्यागः, यागः, एते सर्वेपि पुल्लिङ्गे भवन्ति। तिङन्ताः स्त्रियां भवन्ति, शक्तिः, वृत्तिः, बुद्धिः। जुडन्ताः पठनं, भाषणम्, आह्वानम्, एते सर्वेपि नपुंसकलिङ्गे भवन्ति। तत्र निश्चयः अस्ति। अतः व्याकरणमपि एतस्मिन् कार्ये बोधकत्वेन भवति। अन्यानि अपि भवन्ति। केचित् लिङ्गानुशासनम् इति अधिकृत्य कतिचित् ग्रन्थाः अपि सन्ति। यथा एकं मया इदानीम् एकः ग्रन्थः उद्धृतः खलु, दुर्गासिंहस्य लिङ्गानुशासनम् इति ग्रन्थः इदानीम् ई-पुस्तकालये मध्येपि उपलभ्यते। तत्र प्रायेण 80+ श्लोकाः सन्ति, पद्यानि सन्ति। 87 इति कदाचित् पद्यानि सन्ति। तत्र एवं प्रकाराः अपि वर्णिताः सन्ति। तो तद् भवन्तः एकवारं तद् लघुग्रन्थः, अतः भवद्भिः सः ग्रन्थः अवश्यं पठनीयः। एतद् विषये यः सन्देहः अस्ति तं सन्देहम् अपाकर्तुं सः ग्रन्थः अत्यन्तम् उपकारकः। एवमेव शब्दानां विषये वदामश्चेत् केचित् शब्दाः तादृशाः भवन्ति येषां इत्युक्ते ये शब्दाः नियतलिङ्गाः भवन्ति, एकस्मिन् एव लिङ्गे भवन्ति, परिवर्तनं न भवति। यथा मित्रम् इति शब्दः, रामस्य मित्रं सुग्रीवः। रामस्य मित्रः सुग्रीवः इति प्रयोगः न भवति। मित्रशब्दोऽपि एकः अकारान्त पुल्लिङ्गशब्दोऽपि वर्तते, सूर्यवाचकः। यदा सूर्यवाचकः मित्रशब्दः तदा तु सः शब्दः पुल्लिङ्गे भवति। किन्तु यदा सुहृद्वाचकः भवति तदा नपुंसकलिङ्गे भवति। एवमेव गणेशस्य वाहनं मूषकः। इदानीं वाहनः मूषकः इति कर्तुं न शक्यते। वाहनशब्दः नपुंसकलिङ्गे एव भवति। एवं सुरेशः नाम काचन व्यक्तिः। इदानीं व्यक्तिशब्दः स्त्रियां प्रयोगः। इदानीं ह्यः अपि चर्चा आसीत् खलु, व्यक्तिः, व्यक्तिविवेकः। इदानीम् अनेकार्थकः शब्दः। व्यक्तिर्नाम व्यञ्जनापि, व्यक्तिर्नाम जातिविशिष्ट, किं वदन्ति नव्यनैयायिकाः, व्यज्यते अनया इत्यपि व्यक्तिः। एवं व्यक्तिशब्दः। इदानीं सामान्य पिण्डम् इति शब्दं वदामः, काचन व्यक्तिः। व्यक्तिशब्दः हिंदी भाषायां यस्मिन् अर्थे तस्मिन्नेव अर्थे अथवा कस्मिंश्चिदपि अर्थे संस्कृते भवद्भिः व्यक्तिशब्दः प्रयुज्यते चेत्, यदि प्रयुज्यते तर्हि व्यक्तिशब्दः स्त्रियामेव प्रयुज्यते। अतः काचन व्यक्तिः। यदि अत्र प्रयोगे किं तथा प्रथमवारं यदा प्रयोगं कुर्मः चेत् काचन व्यक्तिः इति सम्यक् न भाति, तर्हि कश्चन जनः इति वक्तुं प्रयोगः कर्तुं शक्यते। एवमेव कलत्रम् इति शब्दः अस्ति। कलत्रम् कलत्रम् इत्यपि नपुंसकलिङ्गे एव प्रयोगः भवति। दाराः इति शब्दः नित्यबहुवचनान्तः शब्दः, एतदपि पुल्लिङ्गे एव एतस्य प्रयोगः। एवम् एतेषु वाक्येषु किं शुद्धं किम् अशुद्धम्?
किं वदति? आकाश उभयथा साधु शब्दगुणकम् आकाशम् अस्ति खलु? अतः अयम् आकाशशब्दः इदानीं पूर्वं नियतलिङ्गाः शब्दाः, इदानीम् उभयलिङ्गशब्दाः, लिङ्गद्वयेपि ये शब्दाः वर्तन्ते, यथा आकाशः इति पुंसि अपि प्रयोगः, क्लीबे अपि प्रयोगः भवति, अतः आकाशः आकाशम्। किन्तु इदानीं लेखने अस्माभिः कुत्र प्रयोगः करणीयः? सामान्यतः प्रचलितस्य एव प्रयोगः श्रेयान् इति वदन्ति, नो चेत् आलङ्कारिकाः आक्षिपन्ति, भाति पद्मः सरोवरे इति प्रयोगः न कर्तव्यः। पद्मम् इति नपुंसकलिङ्गे तस्य प्रसिद्धिः अस्ति। लोके अथवा काव्यकारैः यस्मिन् लिङ्गे प्रयोगः आधिक्येन कृतः तस्मिन्नेव लिङ्गे प्रयोगः करणीयः। किन्तु सामान्यतः अत्र बोधनाय एवम् उभयलिङ्गाः अपि शब्दाः भवन्ति। एवमेव शाकः क्रीतः, शाकं क्रीतम्, एतदपि द्वयमपि वाक्यद्वयमपि साधु। साधु इत्युक्ते विसर्गरहित वाक्यद्वयं साधु, प्रयोगः साधुः। मोदकम् अस्ति, मोदकः अस्ति, एवम् एतत् प्रयोगद्वयमपि दृश्यते। कश्चित् मोदकम् अस्ति, कश्चित् मोदकः अस्ति इति प्रयोगं कुरुते। पुस्तकः अस्ति, पुस्तकम् अस्ति, एतत् पुस्तकशब्दोऽपि उभयथा भवति, पुल्लिङ्गेऽपि भवति, नपुंसकलिङ्गेऽपि भवति। किन्तु अस्माभिः सरलमानकसंस्कृते कुत्र प्रयोगः कर्तव्यः? अलङ्कारशास्त्रानुसारं, साहित्यशास्त्रानुसारं, लोके यस्मिन् लिङ्गे सः शब्दः प्रसिद्धः तस्यैव प्रयोगः कर्तव्यः। तेन नो चेत् अपरस्य सन्देहः उदेति। भवान् पुस्तकः इति वदति, पञ्चजनाः पुस्तकम् इत्येव जानन्ति चेत् भवन्तमेव आक्षिपन्ति, किं रे एषः विद्यावारिधि छात्रः अध्यापकः पुस्तकः इति वदति, पुस्तकं न जानाति। यावत् पर्यन्तं सः न जानाति पुस्तकः अपि भवति, तावत् पर्यन्तं सः भवन्तं निन्दत्येव। अतः किमर्थं निन्दाभाजः भवामः? अतः लोके यत् प्रसिद्धं तस्यैव प्रयोगः कर्तव्यः। एवं मण्डपः अस्ति, मण्डपम् अस्ति, उभयथा प्रयोगः। मण्डपः भवत्सु केचित् गताः स्युः, केचित् गमिष्यन्ति, सर्वेषां क्रमः आगच्छति प्रायेण मुख्यमण्डपं। इदानीम् अस्माभिः एतद् उभयलिङ्गशब्दानाम् एवं नियतलिङ्गाः भवन्ति, उभयलिङ्गाः शब्दाः भवन्ति। एवम् उभयलिङ्गाः शब्दाः अपि त्रिविधाः भवन्ति। केचित् पुल्लिङ्ग नपुंसकलिङ्गयोः भवन्ति, यथा इदानीम् अस्माभिः आकाशः आकाशं, पत्रं पत्रः, वस्त्रं वस्त्रः, द्वयमपि, पुस्तकं पुस्तकः इत्यादयः शब्दाः पुल्लिङ्गे नपुंसकलिङ्गे च भवन्ति। एवम् एकः प्रकारः उभयलिङ्गशब्दानां। द्वितीयः प्रकारः पुल्लिङ्गस्त्रीलिङ्गशब्दाः, पुल्लिङ्गे भवन्ति पुनः स्त्रियां भवन्ति, न तु नपुंसकलिङ्गे न भवन्ति। एवं प्रकारः यथा पिटका पिटकः, पिटकः अभूत् वदन्ति खलु, थोड़ा पुंसि। कंदरा कंदरः, कंदरायां वसति, कंदरे वसति। यष्टिः, यष्टिः इति अयं यष्टिः इयं यष्टिः इति उभयथा प्रयोगः। एवमेव मुष्टिः, इयं मुष्टिः अयं मुष्टिः इति उभयथा प्रयोगः, पुंसि अपि स्त्रियामपि। एवमेव मरीचिः, अयं मरीचिः इयं मरीचिः। मणिः, मणिशब्दोऽपि
पुल्लिङ्गेऽपि स्त्रियाम् अयं मणिः किन्तु सामान्यतः मणिशब्दः पुल्लिङ्गे एव प्रयुज्यते किन्तु स्त्रियाम् अपि अस्ति। एवमेव तरणिः, एवमेव तिथिशब्दोऽपि तिथिः, इयं तिथिः अयं तिथिः इति उभयथा भवति, किन्तु सामान्यतः स्त्रियामेव प्रसिद्धिः, पुल्लिङ्गेऽपि भवितुम् अर्हति। एवमेव रेणुः, अयं रेणुः इयं रेणुः। अत्र प्रमाणम् अस्ति एवं एवमेव सिन्धुः, ज्ञानसिन्धुः, इयं ज्ञानसिन्धुः अयं ज्ञानसिन्धुः। ज्ञानसिन्धुः श्रीमती ज्ञानसिन्धुः एवं भवितुम् अर्हति। एवं पुल्लिङ्ग स्त्रीलिङ्ग शब्दाः, एवं स्त्री नपुंसकलिङ्गाः शब्दाः स्त्रीलिङ्गे भवन्ति पुनः पुल्लिङ्गे न भवन्ति, नपुंसकलिङ्गे भवन्ति। ते कतिचिदेव शब्दाः, मैत्री मैत्र्यं, नगरी नगरं, नगराः इति न श्रूयते खलु। प्रयागराज नगरम् अथवा प्रयाग नगरी, काशी नगरं काशी नगरी, जयपुर नगरं जयपुर नगरी। केचित् सर्वलिङ्गाः भवन्ति। त्रिषु लिङ्गेषु कलशः कलशं कलशी, विशेषणवाक्यानि पाठनीयानि चेत् एवम् उत्तमं भवति। कलशी कलशः कलशं, कलशी पात्री पात्रः पात्रं, त्रिषु लिङ्गेषु। पूर्वं वयं स्त्रीलिङ्गशब्दमेव स्थापयामः खलु, लेडीस् फस्ट्, स्त्रीलिङ्गशब्दः। पात्री पात्रः पात्रम्। एवं शृङ्खला शृङ्खलः शृङ्खलम्। वटी वटः वटं, वटवृक्षः। मठी मठः मठम्। किन्तु प्रायेण पुल्लिङ्ग नपुंसकलिङ्गयोः प्रयोगः भूयान् भवति। दरी दरः दरं, विद्या दर दुर दरी, दीर्घ दरुद्र द्रुम, दरी दरः दरम। दरम नाम रंध्रम, रंध्र विशेषण। विषाणी विषाणः विषाणम्। विषाणं जानन्ति खलु, साहित्य संगीत कला विहीनः साक्षात् पशुपुच्छ विषाणहीनः। एवं मंडली मंडलः मंडलम्। एवं सर्वलिंग शब्दाः भवन्ति। एवं सर्वलिंग शब्देषु विशेषण पदानि अपि भवन्ति खलु। तव तु प्रत्यान्ताः, यदा गतवान् गतवती गतवत्। त्रिषु लिंगेषु बालकः गतवान्, बालिका गतवती, यानं गतवत्। तान्ताः प्राप्तः प्राप्ता प्राप्तं, विशेषण शब्दाः एते सर्वेपि सर्वलिंगे भवन्ति। एतावदेव। इदानीं केवलं भवतां बोधनाय भवन्तः इमान् शब्दान् कथं प्रयुञ्जते अहं न जाने, किन्तु प्रायेण बहुभिः इमे शब्दाः प्रयुज्यन्ते। यथा महिमा गरिमा इत्यादयः शब्दाः हिंदी भाषायां यथा स्त्रियां प्रयुज्यन्ते, तथैव एते शब्दाः संस्कृते अपि तस्मिन्नेव लिङ्गे प्रयुज्यन्ते। शब्दानां प्रयोगविषये, तेषां लिङ्गनिर्धारणविषये बहूनां भ्रमः भवति। अतः तदर्थं कतिचित् अंशाः केवलं भवताम् अभिप्रेरणार्थं
अत्र बीजरूपेण अत्र प्रस्तुताः। एवं नैके शब्दाः सन्ति, तेषां शब्दानां भवद्भिः स्वयं परिचयः प्राप्तव्यः। भवद्भिः परिचयः प्राप्तव्यः। यथा मया उक्तं खलु, काव्यानाम् अध्ययनं करणीयम्। एकं काव्यं यदि वयं पूर्णं पठामश्चेत् तस्मिन् काव्ये अनेके शब्दाः भवन्ति। वयम् अनेकान् शब्दान् काव्यमाध्यमेन ज्ञातुं शक्नुमः। एवं भाषणानि, उत्तमानां विदुषां भाषणानि अस्माभिः श्रोतव्यानि। तेषां तैः ये शब्दाः प्रयुज्यन्ते तद् श्रुत्वा अपि वयं तेषां शब्दानां प्रयोगं कर्तुं शक्नुमः। एवं कोशग्रन्थानां, यथा अमरकोशः अस्ति, वाचस्पत्यम् अस्ति, शब्दकल्पद्रुमः अस्ति, इदानीं मोबैल् मध्येपि उपलभ्यन्ते। अतः चिन्ता नास्ति। भवन्तः तद्व्याजेनापि यः शब्दः यदापि भवद्भिः यदापि यः शब्दः स्मर्यते अथवा प्रयोगं कर्तुम् इष्यते, सः शब्दः कस्मिन् लिङ्गे इति भ्रमः यदि उदेति, तर्हि भवन्तः शब्दकल्पद्रुमं वा अमरकोशं वा दृष्ट्वा तस्य निर्धारणं कर्तुम् अर्हन्ति। एवं कतिचित् पदानि भवतां पुरतः प्रस्तुतानि। संस्कृतभारत्यापि शुद्धिकौमुदी विषये यः अपि मया चर्चा कृता, तत् पुस्तकमपि भवद्भिः एकवारम् अवश्यम् अनुशीलनीयं। पुनः दुर्गासिंहमहोदयस्य एतद् लिङ्गानुशासनम् इति पुस्तकं भवन्तः सकृत् एकवारम् अवश्यम् अनुशीलयन्तु। पुनः यथा प्रथमे मया उक्तं, केवलं ज्ञानमात्रेण सिद्धिर्न, अपि तु प्रयोगेण सिद्धिर्भवति। यावत् वयं प्रयोगं न कुर्मः तावत् ज्ञानमेव न भवति। मया शुद्धम् उच्चारितम् अथवा अशुद्धं प्रयुक्तं ज्ञानमेव न भवति। अतः अस्माभिः वारं वारम् अभ्यासः करणीयः, प्रयोगः करणीयः। प्रयोगः कथं? सामान्यवार्तालापं कुर्मश्चेत् तत्रापि प्रयोगः भवति, भाषणं कुर्मः तत्रापि प्रयोगः भवति, अथवा अनुवादकार्यं कुर्मश्चेत् तत्रापि वयम् एतत् प्रयोगं कुर्मः, लेखनं कुर्मश्चेत् तत्रापि प्रयोगः भवति। अतः अस्माभिः प्रत्यहं भाषणं करणीयं, प्रत्यहं लेखनं करणीयं। लेखनेपि प्रत्यहम् अस्माभिः मौलिकं स्वकीयं यत् चिन्तनम् अस्ति तस्य लेखनं करणीयम्। अपरस्य यद् लिखितम् अस्ति, अपरस्य यः अनुभवः अस्ति, अन्यभाषया यत् लिखितम् अस्ति तस्यापि संस्कृतभाषया लेखनस्य अभ्यासः अस्माभिः करणीयः। एतत् कुर्मश्चेत् अस्माकम् अनुवादकौशलम् अवश्यं विकसितं भविष्यति। वयम् अनुवादकौशले अवश्यं अधिकारं प्राप्स्यामः इत्येव उक्त्वा पुनः भवन्तः सर्वेपि सश्रद्धं हसन्तः मोदमानाः मम वचांसि श्रुतवन्तः। अतः भवद्भ्यः सर्वेभ्योऽपि सादरं धन्यवादान् विज्ञाप्य विरमामि। हरि ओम्। अत्र नागच्छति वा? अत्र असकृत् समयं दत्त्वा वर्षम् अस्मान् उपकुर्वन्तः भवन्ति सर्वदा डॉक्टर मनीष जुगरान् वर्याः। अस्माकं प्रार्थनां कदापि ते न तिरस्कुर्वन्ति। वयं यत्किमपि एतत् पाठनीयमिति सूचयामश्चेत् तद् सहर्षम् अङ्गीकुर्वन्ति। अतः तेषां बहु सहकारं वर्तते। अतः तेभ्यः डॉक्टर मनीष जुगरान् वर्येभ्यः वयं हार्दान् धन्यवादान् वितरामः। एवमेव अग्रेपि प्रार्थयामः, यदा यदा अपेक्षा भविष्यति भवन्तः मार्गदर्शनार्थं कृपया आयान्तु। अस्माकं छात्राणां कृते कृपया समयं प्रयच्छन्तु। भवद्भ्यः धन्यवादाः। भवन्तः पुनः भवतां कार्याणि साधयितुं शक्नुवन्ति। यदि इच्छा अस्ति अत्र भवन्तः भूत्वा पुनः अवलोकनं कर्तुम् इच्छन्ति चेत् तदपि कर्तुं शक्नुमः। भवतां यथा सौकर्यं, यथा इच्छा अस्ति तथा। अग्रे अधुना चायस्य कालः, चायस्य समयः अधुना नास्ति। 5 वादने अद्य चायस्य समयः अस्ति।
IT पञ्चवादने भविष्यति। अद्य बहवः कार्यक्रमाः सन्ति, अतः किमपि आनेतुं न शक्तवन्तः कार्यालयीयः जनाः। अतः इतोपि एकघण्टां यावत् अधुना अस्माकम् अनुवादस्य अभ्याससत्रमस्ति खलु, प्रायोगिकसत्रमस्ति। तर्हि तथैव वयं भवामः। झटिति गत्वा आगच्छन्तु, येषाम् अपेक्षा अस्ति, नो चेत् ते तत्रैव भवन्तु। अत्र तु तथा समयः नास्ति, अत्र कार्यक्रमः चलति। अत्र गन्तुं शक्नुमः, अधुना अत्र गच्छामः, ITEP कक्षायां गच्छामः। केवलं जयपुर भोपाल तत्र गच्छन्तु, तावदेव। रिक्तः अस्ति, अत्र भवन्तु।